संस्कृत EPG पाठशालायां सर्वेषां समुपागतानां स्वागतमहं व्याहरामि। मम नाम रमाकान्त पाण्डेयः। विशेषतः अहं काशीतः समागतोऽस्मि। मदीयं कार्यक्षेत्रं काशीहिन्दुविश्वविद्यालयस्य संस्कृत संकायस्य व्याकरणविभागः विद्यते। तस्मिन् विभागे व्याकरणशास्त्रस्य प्राध्यापको अस्मि अहं। तत्र गीतलकाराणाम् अर्थमीमांसा इति पाठमाश्रित्य विचारार्थं वयमत्र प्रस्तुताः। तत्र कियन्तः गीतलकाराः सन्ति दशलकारेषु इति प्रथमं तावत् वर्गीकरणं करणीयं। तर्हि चत्वारः लकाराः गीतलकाराः सन्ति, षट् लकाराः टित् सन्ति। तर्हि अवशिष्टेषु चतुर्षु लकारेषु क्रमः एष विद्यते इति। प्रथमक्रमः तत्र लङ्लकारः, तदनन्तरं लिङ्लकारः, तदनन्तरं लुङ्लकारः, तदनन्तरं लृङ्लकारः इति व्याकरणस्य गीतलकाराणाम् एष क्रमः विद्यते इति। तत्र कौण्डभट्टः अस्मिन् क्रमे किं वदति, तत्तद् लकाराणां गकारानुबन्धघटितानाम् अर्थः कः अस्ति अत्र विषये कौण्डभट्टः किं वदति, ह्यो भूते प्रेरणादौ च भूतमात्रे लङादयः सत्यां क्रियातिपत्तौ च भूते भाविनि लृङ्गः स्मृताः इति तत्र व्यवस्था तैः कृता इति। तत्र ह्यो भूते प्रेरणादौ च भूतमात्रे लङादयः सत्यां क्रियातिपत्तौ च भूते भाविनि लृङ्गः स्मृताः इति तत्र व्यवस्था तैः अर्थनिर्देशः कृतः। प्रथमं तावत् तैरुक्तं ह्यो भूते लङादयः। लङ्लकारः तत्र आगच्छति ह्यो भूते। ह्यस् इति अव्ययं पदमस्ति। यथा स्वस् इति अव्ययं पदम् आगामिन्यर्थे तावत् प्रयुक्तं भवति, तथैव पूर्वकालिके अर्थे ह्यस् इत्यस्य प्रयोगः भवति। तर्हि ह्यस् भूते लङ्लकारस्य प्रयोगः तत्र कर्तव्यः भवति। ह्यस् भूते इत्यस्य अर्थः अनद्यतनभूते इति। तत्र भविष्यत् कालेपि अद्यतन अनद्यतन भेदेन भविष्यत् द्विविधः विद्यते। भूते तावत् अद्यतन अनद्यतन परोक्ष भेदेन लकारस्य त्रैविध्यं। सामान्यभूतं यत्र पारोक्ष्यं वा अद्यतनं वा अनद्यतनं वा एकं सामान्यं भूतं भवति, एकम् अनद्यतन भूतं भवति, एकम् अनद्यतन पारोक्ष्य भूतं भवति। एवं क्रमेण भूतकालम् आश्रित्य यदा कालस्य विभाजनं कुर्मः तदा अद्यतन अनद्यतन परोक्षादिकम् आश्रित्य भूतस्य त्रयः भेदाः भवन्ति। तर्हि भूतकालिकम् अनद्यतनं पारोक्ष्यमिति एकः कालः, भूतानद्यतन अनद्यतनः द्वितीयः कालः, सामान्यञ्च भूतमिति तृतीयः कालः। एवं क्रमेण तत्र भूते त्रयः भेदाः भवन्ति। एवमेव अनद्यतन भविष्यति, सामान्यञ्च भविष्यत् इति क्रमेण भविष्यत्कालम् आश्रित्य तत्र द्वौ भेदौ वर्तेते। तर्हि वस्तुतः कालस्य तत्र षड्भेदाः भवन्ति। भूतमाश्रित्य त्रयः भेदाः, भविष्यत् कालमाश्रित्य द्वौ भेदौ, एकश्च वर्तमानः इति कृत्वा कालस्य वर्गीकरणे षड्भेदाः भवन्तीति क्रमेण तत् निर्देशस्माभिः कालविषये क्रियते। एकः वर्तमानः, द्वितीयः अनद्यतन भूत परोक्षः, तृतीयः अनद्यतन भूतः, चतुर्थः भूतः, पंचमः अनद्यतन भविष्यत्, षष्ठश्च तत्र सामान्यं भविष्यत् इति। एवं क्रमेण कालस्य षड्भेदाः। षट्सु भेदेषु कालेषु सत्स्वपि तत्र प्रथमं तावत् भूतकालं लङ्लकारञ्च आश्रित्य अत्र वयं पठामः। तत्र ह्यस् भूते तत्र लङ्लकारस्य विधानं भवति इति कौण्डभट्टः प्रतिपादयति। यथा भगवान् पाणिनिः
तदर्थं तावत् सूत्रं वदति अनद्यतने लङ्। अनद्यतनभूतार्थवृत्तेर्धातोर्लङ् स्यात् इति सूत्रस्य वृत्तिः। सूत्रार्थः अनद्यतनभूतार्थवृत्तेः धातोर्लङ् स्यात्। तर्हि अनद्यतनभूतकालिकः यः व्यापारः, व्यापारस्य अनद्यतनभूतत्वविवक्षायां तद्वाचकः यः धातुः, तस्मात् धातोः लङ्लकारस्य प्रयोगो भवति। तर्हि यदि व्यापारः कदाचित् अनद्यतनभूतत्वेन विवक्षितः भवति तदा तत्र लङ्लकारस्य प्रयोगः कर्तव्यः इति अनुशासनं व्याकरणस्य विद्यते। तदर्थम् एव अद्य लोकः प्रवर्तते बोधयितुं प्रयोगकर्तुम् इह पुत्रो अभवत् इति लङ्लकारस्य अनद्यतनभूतकालिकस्य प्रयोगः विद्यते। इह पुत्रो अभवत् इत्यत्र पुत्रकर्तृक अनद्यतनभूतकालिकं पुत्रकर्तृकं भवनम् एवं भूतः तत्र वाक्यार्थबोधः तत्र उत्पद्यते। तद् वाक्यार्थबोधमाश्रित्यैव अत्र अनद्यतनभूतव्यापारस्य विवक्षायां तत्र अभवत् इत्यस्य प्रयोगः तद्वाक्ये भवति। एवं रीत्या तत्र निश्चितं जातं यत् अनद्यतनभूतार्थवृत्तेः व्यापारस्य सत्त्वे लङ्लकारस्य प्रयोगः कर्तव्यः इति निश्चितं जातं। किन्तु भूतत्वं किं भवति, भविष्यच्च किं भवति, वर्तमानस्य परिष्कारसत्त्वेपि भविष्यद्भूतस्य परिष्कारः उपस्कारश्च कः इत्यत्र वर्तमानध्वंसप्रतियोगी समयोत्पत्तिमत्वं भूतत्वं, वर्तमानप्रागभावप्रतियोगी समयोत्पत्तिमत्वं च भविष्यत्वं। घटो भविष्यति इत्यत्र वर्तमानः यः प्रागभावः, तत्प्रागभावप्रतियोगिकः यः भविष्यत्कालः, तस्मिन् काले उत्पत्स्यमाना या क्रिया विद्यते तस्याः क्रियायाः तत्र भविष्यत्वं, भविष्यत्काल की क्रिया तद्वाचकात् धातोः भविष्यत्कालबोधकस्य द्योतकस्य लकारस्य प्रयोगो भवति। एवमेव वर्तमानध्वंसप्रागभावः घटो अभवत् इत्यत्र इदानीं घटः नास्ति, नवा घटः उत्पत्स्यमानः, किन्तु घटः अभवत्, न वर्तते, न उत्पत्स्यते, अभवत् इति रीत्या अत्र वर्तमानप्रागभावः, घटस्य प्रागभावः वर्तमानः ध्वंसाभावः, वर्तमानः यः ध्वंसः तद्ध्वंसस्य यः प्रतियोगी, तत्प्रतियोगिकः यः कालः, तस्मिन् काले उत्पन्ना उत्पत्तिभूता उत्पन्नस्वरूपा या क्रिया, तस्याः क्रियायाः कृते भूतत्वव्यवहारः भवतीति। एवं रीत्या वर्तमानध्वंसप्रतियोगी समयोत्पत्तिमत्वं भूतत्वं, वर्तमानप्रागभाव समयोत्पत्तिमत्वं भविष्यत्वं, प्रारब्ध अपरिसमाप्तत्वं वर्तमानत्वम् इति कालत्रयस्य त्रीणि लक्षणानि अत्र भवतां पुरतः समागतानि सन्ति। क्रमेण तत्र श्रोतव्यं। पुनः अहं तत्र सुस्पष्टार्थम् अस्पष्टं बोधयितुं लक्षणस्वरूपं वच्मि। प्रारब्ध अपरिसमाप्तत्वं वर्तमानत्वम् इति वर्तमानस्य लक्षणं, वर्तमानप्रागभाव समयोत्पत्तिमत्वं भविष्यत्वम्, आहोसित वर्तमानप्रागभावप्रतियोगी समयोत्पत्तिमत्वं भविष्यत्वं, वर्तमानध्वंसप्रतियोगी समयोत्पत्तिमत्वं भूतत्वम् इति कृत्वा कालत्रयस्य त्रीणि लक्षणानि समागतानि सन्ति। एवमेव लङ्लकारस्य प्रयोगानन्तरम् अस्मिन्नेव क्रमे लिङ्लकारस्य प्रयोगः आगच्छति। लिङ्लकारस्य प्रयोगः कुत्र भवति, कस्मिन्नर्थे भवति, तदा कौण्डभट्टः लकारार्थनिरूपणे कथयति ह्यो भूते प्रेरणादौ च भूतमात्रे लङादयः। तो ह्यो भूते इत्यस्य उदाहरणम् अनद्यतने लङ्, प्रेरणादौ इत्यस्मिन् अर्थे कः लकारः प्रयोक्तव्यः, कं लकारं निर्दिशति भट्टः, तदा वक्तव्यं लिङ्लकारः। लिङ्लकारः प्रेरणादौ भवति, प्रेरणायां भवति, आदिना अनेके अर्थाः गृहीतव्याः। तर्हि प्रेरणादौ लिङ्लकारस्य प्रयोगः भवति। तत्र न कुछ प्रमाणं किमस्ति, प्रेरणायां लिङ्लकारस्य प्रयोगः आचार्येण कृतः न वा कृतः इत्यत्रापि तत्र बीजम् उपस्थापनीयम् इति कृत्वा तत्र भगवान् पाणिनिः सूत्रं तावदुपस्थापयति
विधि निमंत्रण मंत्रणाधीष्ट संप्रश्न प्रार्थनेषु लिंग इति सूत्रस्य स्वरूपम। तर्हि क्वचिदपि अस्मिन् सूत्रे प्रेरणायाः उल्लेखः न विद्यते। भवद्भिः अत्र ज्ञेयं कल्पनीयं। कौण्डभट्टः कथयति ह्यो भूते प्रेरणादौ भूतमात्रे लङादयः। तर्हि प्रेरणादौ तत्र गकारानुबन्धलिङ्लकारस्य प्रयोगः, किन्तु प्रेरणायाः उल्लेखः सूत्रे नास्ति। तर्हि अनुशासनमन्तरा कथं तावत् प्रेरणायां लिङ्लकारस्य विधानं करणीयम् इति प्रश्ने तत्र वक्तव्यं यत् भवद्भिः एवं न वक्तव्यं यत् प्रेरणायाः तत्र उल्लेखः सूत्रकारैः न क्रियते। विधिनिमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् इति सूत्रस्य विधि पदार्थस्य व्याख्यावसरे प्रेरणा तावद् आगमिष्यति। तत्र विधि पदार्थे प्रेरणा अनुस्यूता। विधि शब्दस्य पर्यायभूतः शब्दः प्रेरणा इति। विधि प्रेरणयोः तावत् पर्यायत्वं। तर्हि पर्यायत्वेन पर्यायवाचकस्य शब्दस्य प्रयोगः कौण्डभट्टेन कृतः भूषणसारे। तर्हि प्रेरणायां विध्यादौ च लिङ्लकारस्य प्रयोगः। अत्र क्रमेण विचारः कर्तव्यः। यतोहि प्रेरणादौ भूतमात्रे लङादयः इति वाक्ये आदिशब्दस्य प्रयोगः कौण्डभट्टेन कृतः प्रेरणादौ। तर्हि आदिशब्दस्य आदिना कियन्तः अर्थः गृहीतव्यः? तर्हि आदिना तत्र प्रथमं विधिः, तदनन्तरं निमन्त्रणं, तदनन्तरम् आमन्त्रणम्, अधीष्ठं, संप्रश्न, प्रार्थना, प्रार्थनमिति एते अर्थाः आदिशब्देन गृहीतव्याः। एतेषु निर्दिष्टेषु सत्सु विवक्षितेषु सत्सु लिङ्लकारस्य प्रयोगः तत्र कर्तव्यः। तत्र प्रेरणा का स्थिति, विधिः का कः विद्यते इति। यतोहि विध्यर्थविषये न केवलं शाब्दिकानाम् अपि तु विध्यर्थविषये नैयायिकानां, मीमांसकानां, विशेषतः मीमांसकानां तत्र भूयान् विचारः विध्यर्थविषये विद्यते। किन्तु वैयाकरणः न्यायमतं न सहते, मीमांसकानामपि मतं न सहते, अपि तु स्वकीयं स्वतन्त्रं मतं वैयाकरणः शाब्दिकः उपस्थापयति विध्यर्थविषये। तत्र विधिः इत्यस्य अर्थः स्वयमेव तावद् भूषणसारकारः निर्दिशति। विधिः प्रेरणं। विधिः प्रेरणम् इत्यस्य अर्थः यद्विषयकस्य ज्ञानस्य प्रवृत्तिजनकत्वं तदेव प्रेरणमिति। यद्विषयकं ज्ञानं प्रवृत्तिमुत्पादयति तद्ज्ञानस्यैव प्रेरणात्वेन प्रेरणापदेन ग्रहणं भवति। अत्र विधिः प्रेरणमिति उदाहरणं तैः दीयते। भृत्यादेः निकृष्टस्य प्रवर्तनं विधिः। भृत्यादेः निकृष्टस्य प्रवर्तनं। तर्हि भृत्यादेः निकृष्टस्य प्रवर्तनं विधिः। यत्र प्रवर्तकः न भवति, यथा वेदे कश्चन पुरुषः प्रवर्तकः न विद्यते। लोके तावत् प्रवर्तकत्वेन पुरुषः स्थितिः यथा जलम् आहरेत् इति लौकिकम् उदाहरणं। जलकर्मक आहरणे तावत् प्रवर्त्यः जलकर्मकम् आहरणं करोति। प्रवर्त्यः स च प्रवर्त्यः यः आहरणकर्ता यः जलम् आहरति सः प्रवर्त्यः विद्यते। प्रवर्तकः कश्चनन्यः। तर्हि प्रवृत्त्यनुकूलव्यापारः प्रवर्तकस्य। प्रवर्तकः प्रवर्त्यं प्रवर्तयति जलाहरणे, तस्मात् प्रवर्तना अत्र विद्यते। प्रवृत्तिप्रयोजकं किमपि ज्ञानं विद्यते, तद्ज्ञानीयविषयता अवच्छेदकं यत् तत् प्रवर्तनात्वं, तर्हि सा एव प्रेरणा। तर्हि प्रवृत्तिप्रयोजकं ज्ञानं किं किम् अस्ति, तज्ज्ञानस्य स्वरूपं, तस्य ज्ञानस्य कीदृशं स्वरूपं, यद्ज्ञानम् अस्मान् प्रवर्तयति। तर्हि यद्ज्ञानं यद्विषयकं ज्ञानम् अस्मान् प्रवर्तयति तद्ज्ञानीयविषयता अवच्छेदकः यः कश्चन भवति स एव तत्र प्रेरणापदेन विधिपदेन गृहीतो भवति। एवञ्च तत्र भृत्यादेः निकृष्टस्य प्रवर्तनं विधिः। एवमेव निमन्त्रणं, नियोगकरणम् अवश्यं करणीयं, तत्रापि प्रवर्तनास्ति। अवश्यं करणीयं। यथा
श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनं दौहित्रभोजनम् अवश्यं तत्र श्राद्धे भवेत् तर्हि आवश्यके श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनं निमन्त्रणम् इत्यस्य विवरणं तत्र वर्तते। तर्हि इह दौहित्रः भुञ्जीत एव तर्हि दौहित्रः श्राद्धे भुञ्जीत एव भुञ्जीत एतादृशं यद्वाक्यं तद्वाक्यं प्रेरणाविषयकं दौहित्रं प्रवर्तयति विप्रं निमन्त्रयते निमन्त्रणस्य उदाहरणं विप्रस्य नियोगकरणं नियोगकरणम् इत्यस्य अर्थः प्रवृत्त्यनुकूलव्यापारः यः व्यापारः प्रवृत्तिम् उत्पादयति तादृशस्य प्रयोजकवृत्तिव्यापारस्य तत्र विवक्षा अत्र विद्यते। तर्हि एवम् अध्येयं यत्र प्रवर्तकः न भवति वेदादौ तत्र शब्दः एव प्रवर्तकः शब्दः एव अस्मान् प्रवर्तयति। यथा स्वर्गकामो यजेत् तर्हि स्वर्गकामो यजेत् इति विधिवाक्यमस्ति। अत्र प्रवर्तकः पुरुषः नास्ति शब्दः एव यजेत् इति लिङ् इत्याकारक शब्दप्रयोग एव लिङ् शब्दः एव अस्मान् यागे प्रवर्तयति। स्वर्गकाम कर्तृक कर्तृका यागकर्णिका इष्टसाधिका अत्र भावना या भावना विद्यते सा भावना प्रवर्तकस्य तर्हि शब्दस्य शब्दवृत्तिः तर्हि शब्दे स्थिता या भावना सा भावना शाब्दी पुरुषरूपे अर्थे वर्तमाना भावना तत्र आर्थी। तर्हि भावनायाः द्वैविध्यं नैः मीमांसकैः उच्यते शाब्दी भावना आर्थी भावना इति। तर्हि वेदादौ पुरुषरूपस्य अर्थस्य संभवात् शब्देव अस्मान् प्रवर्तयति तत्तद्कर्मणि यागादिकर्मणि अस्मान् प्रयोजयति। तस्मात् प्रयोजकः शब्दः प्रयोजकवृत्ति या भावना व्यापारः स प्रयोजक भूते शब्दे तस्मात् इयं भावना लिङ्गतेन लिङ्गत्वावच्छिन्ना या भावना लिङ्गतेन बोध्या या भावना सा भावना शाब्दी पुरुष वृत्ति या भावना सा भावना आर्थी अर्थपदेन पुरुषस्य ग्रहणं भवति। एवं रीत्या तत्र विध्यर्थस्य विचारः तत्र विधिनिमन्त्रणामन्त्राधीश संप्रश्न प्रार्थनेषु सूत्रप्रसङ्गे कृतो विद्यते। एवमेव निमन्त्रणम् इत्यस्य अर्थस्माभिः पूर्वमेव प्रतिपादितः। नियोगकरणं नियोगः प्रवृत्तिः तत्करणं तदनुकूलव्यापारः प्रवृत्तिजनकव्यापारः एव निमन्त्रणं। प्रवृत्तिजनकव्यापारः इति कथनेन प्रेरणा आगच्छति। यः व्यापारः प्रवर्तयति श्राद्धे दौहित्रं प्रवर्तयति अयं दौहित्रः श्राद्धे भोजनं कुर्यात् अवश्यम् इति कृत्वा तत्रापि प्रेरणा अवश्यं तत्र प्रवृत्तिजनकव्यापारः तत्रापि अस्ति। अतः प्रवृत्तिजनकव्यापारस्य सत्त्वेन तत्रापि प्रेरणा विद्यते। तस्मादेव इह भुञ्जीत् इति लिङ्लकार घटितस्य वाक्यस्य प्रयोगः लोके दृश्यते। एवमेव विधि निमन्त्रणं तदनन्तरं लिङ्लकारः तृतीयः अर्थः आगच्छति आमन्त्रणम्। आमन्त्रणे अर्थेपि लिङ्लकारस्य प्रयोगः भवति। आमन्त्रणं यथा स्वेच्छया व्यवहारः स्वेच्छाचारः कामाचारः आमन्त्रणं कामं यथा कामं यथेच्छं यः आचारः विद्यते यः व्यवहारः विद्यते यथेच्छया प्रवृत्तिः विद्यते तत्रापि प्रेरणा कश्चन स्वेच्छया कर्मणि अप्यस्मान् प्रवर्तयति तर्हि स्वेच्छया यः प्रवृत्तिजनकव्यापारः स्वेच्छया यस्य प्रवृत्तिः स्वकीयेन ज्ञानेन तस्य यत्र प्रवृत्तिः तदीयं ज्ञानमेव प्रवर्तकम् इति कृत्वा तत्र आमन्त्रणं कामाचारः स्वेच्छया प्रवृत्तिजनकव्यापारः। तर्हि यथा इह भुञ्जीत नमा एवं भूतः यः व्यापारः सः व्यापारः आमन्त्रणपदेन गृहीतो भवति। अयमपि व्यापारः लिङ्गशब्देन द्योत्यः। एवञ्च तत्र इह भुञ्जीत नमा इत्याकारक शब्दप्रयोगे आमन्त्रणे लिङ्लकारस्य प्रयोगः।
एवमेव विधि निमंत्रणम आमंत्रणम अधीष्टम अधीष्टे अर्थेपि लिंगलकारस्य प्रयोगः भवति। अधीष्ठः कः भवति? सत्कारपूर्वको व्यापारः। भवान् माणवकं वेदम् अध्यापयेत्, भवान् माणवकं वेदम् अध्यापयेत् एवं भूतं यद्वाक्यं तद्वाक्यं लिङ्घटितं। लिङ्लकारस्य प्रयोगः भवति अत्र अधीष्टे रूपे अर्थे तावत् लिङ्लकारस्य प्रयोगः। अधीष्टम् इत्यस्य अर्थः सत्कारपूर्वकः व्यापारः। सत्कारपूर्वक व्यापारी लिङ्लकारस्य प्रयोगः अस्माभिः कृतः। तदर्थस्य द्योतनं तावत् लिङ्लकारेण भवति। तस्मादिति कदाचित् इदं वाक्यम् आगच्छति, वाक्यप्रयोगः भवति, भवान् व्याकरणं वेदं वा अध्यापयेत् इति सत्कारेण तावत् अस्माभिः प्रयोगः क्रियते। तदा अधीष्टरूपस्य अर्थस्य द्योतनं प्रकाशनं तत्र लिङ्लकारेण भवति। पुनः सम्प्रश्नं, सम्प्रश्न इत्यस्मिन् अर्थेपि लिङ्लकारः आगच्छति। तर्हि सम्प्रश्न इत्यस्य अर्थः अनिर्धारणं, निश्चायकं न भवति। वेदम् अधीत उत्तरकम् अत्र सम्प्रश्नः विद्यते। विकल्पद्वयं, विकल्पद्वय मध्ये कस्यचित् विकल्पस्य निर्धारणं न भवति, तदा सम्प्रश्नः तावत् भवति। तस्मिन् सम्प्रश्ने अर्थे लिङ्लकारस्य प्रयोगः दृश्यते। यथा वेदम् अधीत उत्तरकं, वेदस्य अध्ययनम् अस्माभिः करणीयम् अस्ति, तर्कस्य अध्ययनम् अस्माभिः करणीयम् अस्ति इति विकल्पद्वय मध्ये निश्चितः विकल्पः अस्माभिः तत्र न कृतः, अतएव अत्र सम्प्रश्नः विद्यते। सम्प्रश्नमेव द्योतयितुम् अधीत इत्यत्र लिङ्लकारस्य प्रयोगः कृतो वर्तते। एवं रीत्या अत्र सम्प्रश्नस्य उदाहरणं। तर्हि प्रार्थना, प्रार्थनायामपि लिङ्लकारस्य प्रयोगः भवति। प्रार्थना अस्माभिः निवेदनं तत्र क्रियते। भवान् मत्पुत्रम् अध्यापयेत्, अत्र प्रेरणा नास्ति, केवलम् अध्यापयितारं प्रति अस्माकं निवेदनम्, अस्माकं प्रार्थनम् अस्ति। तर्हि प्रार्थनायामपि लिङ्लकारस्य प्रयोगः तावदस्माभिः कृतः। एवं रीत्या एतेषु अर्थेषु तावत् लिङ्लकारस्य प्रयोगः भवति। एतेषु अर्थेषु वाच्येषु, एतेषु अर्थेषु देत्वेषु वा लिङ्लकारस्य प्रयोगः। अतएव सिद्धान्तकौमुदीकारः वृत्तिं यदा लिखति तदा वृत्तौ किं कथयति? एतेषु देत्वेषु वाच्येषु वा वाच्यत्वमपि सम्भवति, द्योत्यत्वमपि सम्भवति। तस्मात् एतस्मिन् अर्थे लिङ्लकारस्य प्रयोगः करणीयः। सम्प्रति तेषाम् अर्थानां क्रमशः वर्गीकरणम् अस्माभिः क्रियते। प्रथमः अर्थः तत्र विधिः, यस्य विवेचनं प्रेरणात्वेन प्रेरणारूपेण अस्माभिः क्रियते। द्वितीयः अर्थः निमन्त्रणं, यस्य अर्थः नियोगकरणं। तृतीयः अर्थः आमन्त्रणं, यस्य अर्थः कामाचारः, स्वेच्छाव्यवहारः। चतुर्थः अर्थः तावत् सम्प्रश्नः, अधीष्टं सत्कारपूर्वकः व्यापारः। चतुर्थः अर्थः तावदस्ति प्रार्थना, निवेदनम्। एतेषु अर्थेषु लिङ्लकारस्य प्रयोगः कर्तव्यः। तत्र प्रवर्तना परिष्करणीया भवति। यतोहि प्रवर्तनायां लिङ्लकारः इति सर्वैः दार्शनिकैः उच्यते। तत्र प्रथमं न्यायमतम् अस्माभिः उपस्थाप्यते। प्रवृत्तिजनकं यद्ज्ञानं, यद्विषयकं ज्ञानं प्रवृत्तिं जनयति, तज्ज्ञानीयविषयतावच्छेदकं प्रवर्तनात्वं, प्रवृत्तिजनकज्ञानविषयतावच्छेदकवत्वं प्रवर्तनात्वं। यत् प्रवर्तनात्वं लक्षितं, प्रवर्तनायाः स्वरूपं यत् उपदर्शितं, तत्र प्रवृत्तिप्रयोजक प्रवृत्तिजनकज्ञानपदेन नैयायिकैः कीदृशं ज्ञानम् अङ्गीक्रियते? यद्ज्ञानं, यद्विषयकं ज्ञानं प्रवर्तयति तच्च ज्ञानं कीदृशं? तर्हि नैयायिकैरुच्यते ज्ञानं प्रवृत्तिजनकं ज्ञानं त्रिविधं भवति। इष्टसाधनत्वप्रकारकं ज्ञानं, कृतिसाध्यत्वप्रकारकं ज्ञानं, बलवद अनिष्ट अननुबन्धित्वप्रकारकं ज्ञानम् इति त्रिविधं ज्ञानम् अस्मान् तत्तद् कर्मणि प्रयोजयति। तर्हि इष्टसाधनत्वप्रकारकं ज्ञानं तद्ज्ञानीयविषयता इष्टसाधनत्वे, इष्टसाधने, तदवच्छेदकं यदिष्टसाधनत्वं तदेव प्रवर्तनात्वं। तर्हि प्रवर्तनात्वं तावत् तेषां मते त्रिविधं भवति। इष्टसाधनत्वमपि प्रवर्तना,
कृति साध्यत्वं प्रवर्तनात्वं प्रवर्तना इति बलवदनिष्ठाननुबन्धित्वमपि प्रवर्तनात्वेन तत्र गृहीतं तैः। तर्हि नैयायिकस्य एतादृशी रीतिः विद्यते यत् प्रवृत्तिजनकज्ञानविषय औच्छेदकत्वं प्रवर्तनात्वं। तर्हि इष्टसाधनत्वप्रकारकं ज्ञानं यथा यागकर्मणि कश्चन प्रवृत्तो भवति। किमर्थं प्रवृत्तो भवति? स्वर्गं कामः कश्चित् जनः यागकर्मणि यदि प्रवृत्तः तर्हि कथं प्रवृत्तः, प्रवृत्तिकारणं किमस्ति? तदा सः प्रथमं तावत् तस्य ज्ञानं भवति। सः ज्ञानं करोति यत् अयं यागः मदिष्टसाधनः। यदि अयं यागः मदिष्टसाधनः एवं भूतं तस्य ज्ञानं भवति, तदा तस्मादेव ज्ञानात् यागकर्मणि सः प्रवृत्तो भवति। पुनः न केवलं नैयायिकः कथयति, न केवलम् इदं यागकर्ममदिष्टसाधनमिति ज्ञानमात्रेण एतद् ज्ञानेनैव तत्र यागकर्मणि तस्य प्रवृत्तिः न भवति। यदि तस्य पार्श्वे तादृशं सामर्थ्यमेव नास्ति, ज्ञानमस्ति, तस्य यागकर्तुः ज्ञानमस्ति यदि यागः अस्माभिः अभिधीयते, यागः अनुष्ठीयते, तदा अयं यागः मदिष्टसाधनः मदिष्टसाधकः इति तस्य ज्ञानमस्ति। किन्तु यागार्थं तस्य तादृशं साधनं तादृशं सामर्थ्यं नास्ति, तदा यागकर्मणि सः कथं प्रवृत्तो भविष्यति? तस्मात् न केवलम् इष्टसाधनत्वप्रकारकं ज्ञानं प्रवर्तकम्, अपि तु इदं कर्म मत्कृति साध्यम्, अयं यागः मत्कृति साध्यः इति कृति साध्यत्वप्रकारकं यद्ज्ञानम् इदमपि ज्ञानं प्रवृत्तिप्रयोजकं प्रवृत्तिजनकज्ञानं ज्ञानीयविषयतावच्छेदकं कृति साध्यत्वं तत्प्रवर्तनात्वम् एतावता कृति साध्यत्वमपि तत्र प्रवर्तनात्वेन गृहीतव्यं। केवलेन इष्टसाधनत्वेन इष्टसाधनत्वप्रकारकज्ञानेन तत्र प्रवृत्तिः न भवति सामर्थ्याभावात्। अतः कृति साध्यत्वप्रकारकं ज्ञानमपि तत्कर्मणि गृहीतव्यम्। एवमेव तृतीयमपि ज्ञानं प्रयोजकं भवति, प्रवृत्तिजनकं भवति। यथा तत्र सेनयागः सर्पयागः क्रियते इति, किन्तु सर्पयागकर्मणि कस्यचित् प्रवृत्तिः न भवति। यतोहि यदुच्येते इष्टसाधनत्वप्रकारकं ज्ञानं नास्ति, तेनापि यागेन कदाचित् स्वर्गः प्राप्तः स्यात्, कस्यचित् इष्टस्य वस्तुनः प्राप्तिः स्यात्। तर्हि इष्टसाधनत्वप्रकारकज्ञानस्य सत्त्वे कृतिसाध्यत्वप्रकारज्ञानस्य सत्त्वेपि इदं कर्म बलवद् अनिष्ट अननुबन्धी नास्ति। तस्मात् अस्मिन् कर्मणि अननुबन्धित्वप्रकारकं ज्ञानं न भवति। तस्मादेव तत्कर्मणि प्रवृत्तिः तस्य न भवति। तस्मात् बलवदनिष्ठाननुबन्धित्वप्रकारकं ज्ञानमपि तत्र प्रवृत्तिजनकं ज्ञानम्। अतः ज्ञानस्य त्रैविध्यं तैः नैयायिकैः अङ्गीक्रियते। इष्टसाधनत्वप्रकारकं ज्ञानमपि प्रवृत्तिजनकं, कृतिसाध्यत्वप्रकारकमपि ज्ञानं प्रवृत्तिजनकम्, एवमेव बलवदनिष्ठाननुबन्धित्वप्रकारकं ज्ञानमपि तत्र प्रवृत्तिजनकं। तस्मात् प्रवृत्तिजनक ज्ञानीयविषयतावच्छेदकरूपेण कृतिसाध्यत्वम् इष्टसाधनत्वं बलवदनिष्ठाननुबन्धित्वमिति त्रिविधं तावत् स्वीकृतं। तस्मात् प्रवर्तनात्वं त्रिषु विद्यते इति नैयायिकैः प्रवृत्तिप्रयोजकज्ञानत्वेन ज्ञानत्रयस्य ग्रहणं तैः कृतम् इति न्यायमतं। किन्तु वैयाकरणैः आहोस्यत् मीमांसकैः किं स्वीक्रियते? विधिविषये प्रेरणाविषये लक्षणं सर्वेषां मते सामान्यमेव प्रवृत्तिजनक ज्ञानविषयतावच्छेदकत्वं प्रवर्तनात्वं सर्वेषां मते सामान्यमिदं लक्षणं। किन्तु ज्ञानमेव भिन्नं भिन्नं सर्वेषु दर्शनेषु। तत्र मीमांसकैरुच्यते, मीमांसकेष्वपि केचन मीमांसकाः केवलम् इष्टसाधनत्वमेव प्रवृत्तिप्रयोजकं ज्ञानं नास्ति अन्यत् किमपि ज्ञानम् इति केचित् मीमांसकाः वदन्ति। केचन च इष्टसाधनत्वं कृतिसाध्यत्वमिति ज्ञानद्वयं तावत् केचन अङ्गीकुर्वन्ति इति मीमांसकेष्वपि परस्परं विवादः। तस्मात् एवं तावद्
अस्मिन् पाठे निर्णयं यत् केचन मीमांसकाः कृतिसाध्यत्वप्रकारकं ज्ञानमपि प्रवृत्तिजनकम् इष्टसाधनत्वप्रकारकं ज्ञानमपि प्रवृत्तिजनकम् इति केचन स्वीकुर्वन्ति, केचिच्च केवलम् इष्टसाधनत्वप्रकारकं ज्ञानमेव प्रवृत्तिप्रयोजकम् इति केचन अङ्गीकुर्वन्ति इति निर्णयः तत्र मीमांसकेषु विद्यते। किन्तु वैयाकरणाः न्यायमतमपि न सहन्ते, मीमांसकमतमपि न तावत् ते सहन्ते, तेषां भिन्नं तावत् मतं विद्यते। तैरुच्यते कृतिसाध्यत्वप्रकारकज्ञानं प्रवृत्तिजनकं नास्ति, इष्टसाधनत्वेनैव गतार्थत्वात् अन्यथा सिद्धत्वात् बलवदनिष्टाननुबन्धित्वप्रकारकं ज्ञानमपि अनुमेयं, तस्यापि ज्ञानस्य प्रवृत्तिप्रयोजकत्वं वैयाकरणैः नाङ्गीक्रियते। वैयाकरणैः केवलम् इष्टसाधनत्वप्रकारकं ज्ञानमेव प्रवृत्तिप्रयोजकं प्रवृत्तिजनकम् इति अङ्गीक्रियते। तस्मात् वैयाकरणानां मते प्रवर्तनात्वं तत्र इष्टसाधनत्वप्रकारकज्ञानविषयतावच्छेदिकीभूतं यत्तत्त्वम् इष्टसाधनत्वं तर्हि इष्टसाधनत्वमेव प्रवर्तनात्वम् इति व्याकरणसिद्धान्तः। इसलिए सर्वैः एवं स्वीकर्तव्यः यद् वैयाकरणानां मते केवलम् इष्टसाधनत्वमेव प्रवर्तनात्वम्, अन्येषु प्रवृत्तिप्रयोजकज्ञानविषयतावच्छेदकतया कृतिसाध्यत्वं बलवदनिष्टाननुबन्धित्वं वा नाङ्गीक्रियते इति अस्माकं सिद्धान्तः। किञ्च अत्र चतुर्षु स्थलेषु विधि निमन्त्रण आमन्त्रण अधीष्टे इत्येतावत् पर्यन्तेषु तावत् सर्वत्रापि प्रवर्तना अनुस्यूता वर्तते। विधिः प्रेरणायां प्रवर्तना भवत्येव, निमन्त्रणेपि आवश्यके श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनम् अत्रापि प्रवर्तना, आमन्त्रणम् अत्रापि प्रवर्तना, अधीष्ठ सत्कारपूर्वकव्यापारः भवान् माणवकमध्यापयेत् इत्यत्रापि प्रवर्तना, माणवककर्मकमध्यापनं वदिष्ठसाधनम् एतादृशं ज्ञानम् अध्यापयितुः भवति। तस्मात् इष्टसाधनत्वप्रकारक ज्ञानस्य प्रवर्तनात्वभूतस्य ज्ञानस्य तत्रापि सत्वात् तत्रापि प्रवर्तना अस्त्येव। तस्मात् विधिनिमन्त्रणमन्त्रणाधीष्ठिति चतुर्षु अर्थेषु प्रवर्तनात्वस्य अनुस्यूतत्वात् किमर्थं तावत् पृथक् पृथक् ग्रहणं विद्यते। प्रवर्तनायां लिङ् विधातव्यं, प्रवर्तनायां लिङ् इत्येव सूत्रं करणीयं। किमर्थं भिन्नं भिन्नं विधेः ग्रहणं, निमन्त्रणस्य ग्रहणम्, आमन्त्रणस्य अधीष्ठस्य पृथक् पृथक् सूत्रे ग्रहणं किमर्थम् इति विचारः कर्तव्यः। अतएव भर्तृहरिः तावद् वदति अत्र विषये अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुर्ष्वपि, तथैव लिङ्ग विधातव्यः किं भेदस्य विवक्षया, भेदस्य पृथक् पृथक् करणस्य कोपयोगः। तर्हि किं करणीयं तदा स्वयमेव अग्रे लिखति भगवान् भर्तृहरिः प्रवर्तना विषये। न्याय व्युत्पादनार्थं प्रपञ्चार्थम् अथापि वा किमर्थं भेदस्य भिन्नस्य भिन्नस्य अर्थस्य सूत्रे उपादानं भगवता सूत्रकारेण कृतम् इति प्रश्ने स्वयमेव उत्तरयति आचार्यः। न्याय व्युत्पादनार्थं प्रपञ्चार्थम् अथापि वा, न्यायः कः कः न्यायः यस्य न्यायस्य व्युत्पादनार्थं तत्र पृथक् पृथक् ग्रहणं करोति, तर्हि न्यायो नाम व्युत्पत्तिः। सर्वेषां वैशब्देन व्युत्पत्तिः स्यात्, विसकलितं सुस्पष्टं भिन्नं विस्तृतं ज्ञानं स्यात्, तदर्थं तावत् भेदस्य विवक्षणं क्रियते। तर्हि न्यायस्य व्युत्पादनार्थं व्युत्पत्तेः व्युत्पादनार्थं व्युत्पत्तिः विस्तरेण तावद् आगच्छेत्, तदर्थं तावत् भेदस्य विवक्षा अत्र क्रियते इत्येकम् उत्तरम्। न्यायव्युत्पादनार्थं वा द्वितीयं समाधानं प्रपञ्चार्थं। प्रपञ्चः विस्तारः, विस्तारार्थं विस्तारपूर्वकं वर्णनार्थं विस्तारकरणार्थम् आचार्यः भगवान् पाणिनिः विधि निमन्त्रण आमन्त्रण अधीष्ठ इति अर्थस्य पृथक् पृथक् तावद् उपादानं करोति। तर्हि अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुर्ष्वपि न्याय तत्रैव लिङ्ग विधातव्यः किं भेदस्य विवक्षया
न्यायव्युत्पादनार्थं प्रपञ्चार्थम् अथापि वा इति धिया तर्हि प्रेरणायाः एवं च अन्ये ये केचन अर्थाः तेषाम् अर्थानां निरूपणमत्र कृतं। तस्मिन् अर्थे लिङ्लकारस्य प्रयोगः कर्तव्यः इति निर्णयः व्याकरणेन जातः। तदनन्तरं कौण्डभट्टः लिङ्लकारस्य प्रयोगानन्तरं लुङ्लकारस्य प्रयोगः क्व कर्तव्यः, लुङ्लकारस्य प्रयोगव्यवस्थां दर्शयति, उपस्थापयति। लुङ्लकारः कस्मिन् अर्थे तदा भूतमात्रे लङादयः कौण्डभट्टः निर्दशति। तर्हि ह्यो भूते प्रेरणादौ भूतमात्रे लङादयः, तर्हि भूतमात्रे लङादयः, तर्हि भूतमात्रे लङ्लकारस्य प्रयोगः भवति। यदि भूतमात्रे इत्यस्य कः अर्थः भूतसामान्ये, न तत्र तस्मिन् भूते पारोक्ष्यं विवक्षितं न वा तस्मिन् भूते अनद्यतनं तावद् विवक्षितं, सामान्यं भूतं यत्र भवति तत्र लुङ्लकारस्य प्रयोगः भवति। यथा इहि भवान् भवतां पुत्रः, इहि पुत्रः अभूत् इति प्रयोगः तत्र सामान्यतया अस्माभिः क्रियते। एवं रीत्या भूतसामान्ये लुङ्लकारस्य प्रयोगः, तथैव लृङ्लकारस्यापि प्रयोगः कर्तव्यः। भाविनी अर्थे हेतुहेतुमद्भावे क्रियायाः अनिष्पत्तौ गम्यमानायां, तर्हि क्रियायाः अनिष्पत्तौ अनिष्पत्तिः असिद्धिः, क्रियायाः असिद्धिः गम्यमानायां यत्र हेतुहेतुमद्भावः कार्यकारणभावः भूतकालिकः भविष्यत्कालिको वा यदि कार्यकारणभावः तदा तस्मिन् अर्थे भूते भाविनि लृङ्गः स्मृताः इति वाक्यं तैरुक्तं। तर्हि लृङ्लकारस्य प्रयोगः भूतकालिककार्यकारणभावे क्रियायाः निष्पत्तौ गम्यमानायां भविष्यत्कालिकपि क्रियायाः निष्पत्तौ गम्यमानायां भविष्यत्कालिकभूतकार्यकारणभावे लृङ्लकारस्य प्रयोगः तावद् विधातव्यः। यथा सुवृष्टिश्चेद् अभविष्यत् सुभिक्षम् अभविष्यत्, तर्हि सुवृष्टिश्चेद् अभविष्यत् इत्यत्र सुवृष्टिः सुभिक्षं प्रति कारणम्। अत्र भविष्यत्कालिकं वर्णनं, यदि भविष्यत्काले सुवृष्टिः भविष्यति तदा सुभिक्षम् आगमिष्यति। एवं रीत्या तत्र भविष्यत्कालिकस्य कार्यकारणभावस्य वर्णनं तैः कृतं। तादृशं कार्यकारणभावं मनसि कृत्य लृङ्लकारस्य प्रयोगः तत्र व्यवस्थापितो विद्यते। एवं रीत्या तत्र अस्मिन् पाठे अस्माभिः अधीताः पठिताः चत्वारः लकाराः लङ्लकारः, यस्य निरूपणं तावत् अनद्यतने भूते अस्माभिः कृतं। तदनन्तरं लिङ्लकारः, लिङ्लकारस्य अनेके अर्थाः अस्माभिः व्युत्पादिताः। विधिः, निमन्त्रणम्, आमन्त्रणम्, अधीष्ट, सम्प्रश्न, प्रार्थना, षट् अर्थाः लिङ्लकारस्य निरूपिताः। तेषु षट्सु अर्थेषु तत्र विधिः इत्यस्य कः अर्थः इत्यत्रापि न्यायमतं, तत्रापि मीमांसकमतं, तत्रापि शाब्दिकमतं सिद्धान्ततया अस्माभिः उपस्थापितं। तदनन्तरं लृङ्लकारस्य प्रयोगः कस्मिन् अर्थे कर्तव्यः इत्यस्मिन् विषयेपि महती चर्चा अस्माभिः तत्र कृता। एतावत्पर्यन्तं सर्वं समीक्ष्य विचार्य च धन्यवादम् अहं वितरामि। धन्यवादाः, विरमामि।